श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधिष्ठाय मनश्चायं विषयानुपसेवते। श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणम् एव च। अधिष्ठाय मनः च अयं विषयान् उपसेवते। श्रोत्रं चक्षुः स्पर्शनं च। श्रोत्रं चक्षुस्पर्शनं च। रसनं घ्राणमेव च। रसनं घ्राणमेव च। अधिष्ठाय मनश्चायम्। अधिष्ठाय मनश्चायम्। विषयानुपसेवते। विषयानुपसेवते। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। श्रोत्रश्चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधिष्ठाय मनश्चायं विषयानुपसेवते। अधिष्ठाय मनश्चायं विषयानुपसेवते। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधिष्ठाय मनश्चायं विषयानुपसेवते। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधिष्ठाय मनश्चायं विषयानुपसेवते।